एकमेव सूत्रमस्ति ईक्षति कर्मव्यपदेशात् सः इति। तत्र प्रश्नोपनिषदि सत्यकामप्रश्नः इति अस्ति। तत्र अतहैनं शैभ्यः सत्यकामः पप्रच्छ सयोः वै तद् भगवन् मनुष्येषु प्रायणान्तमिदोङ्कार उपासीत कथमं वा लोकं जयति इति प्रश्नानुसारेण तत्र समाधानम् एतद्वै सत्यकाम परं च अपरं च वर्म यद् ओङ्कारः तस्मात् विद्वान् एतेनैव आयतनेन एकतरम् अन्वेति इति समाधानम् उक्त्वा तदनन्तरं तत्र अकार उकार मकारत्रयात्मक तत्र ओङ्कारं सकलमात्राविशिष्टम् अज्ञात्वा तत्र एकमात्रमेव यः उपासीत पुनः मात्राद्वयमेव यः उपासीत तस्य फलं च उक्त्वा तदनन्तरं तद् यः पुनरेतं त्रिमात्रेण ओमित्येतेनैव अक्षरेण परं पुरुषम् अभिध्यायीत स तेजसी सूर्ये सम्पन्नः यथा पादोदरः त्वचा विनिर्मुच्यते एवं वै स पाप्ना विनिर्मुच्यः स सामभिर्उन्नीयते ब्रह्मलोकम् इति उक्त्वा तदनन्तरं सामभिर्उन्नीयते ब्रह्मलोकम् इति कृत्वा तदनन्तरं एतस्मात् जीवगणात् परात् परं पुरुषमीक्षते इति उक्तम्। अयमेव वाक्यः अत्र विषयवाक्येन अत्र स्वीक्रियते। अत्र अस्मिन् वाक्ये अत्र अपरं ब्रह्म प्रतिपाद्यते वा अथवा परं ब्रह्म प्रतिपाद्यते वा इति अत्र सन्देहः। तत्र प्रथमतः अपरं ब्रह्म नाम किम् इति चेत् अपरं ब्रह्म नाम अत्र कार्यं ब्रह्म इत्यपि उच्यते। तत्र हिरण्यगर्भः तत्र लिङ्गसमष्ट्यात्मा यस्मिन् सर्वे जीवाः सम्मताः इति तदेव तत्र जीवगणः इति उच्यते इति। तत्र प्रथमतः संशयः किमर्थम् इति चेत् अत्र एतेनैव आयतनेन परं च अपरं च एकतरम् अन्वेति इति उभयोः अत्र प्रतिपाद्यमानत्वात् परं वा ब्रह्म वक्तुं शक्यते अपरं वा ब्रह्म वक्तुं शक्यते इति अत्र संशयः भवति। अत्र एवं प्राप्ते अत्र प्रथमतः पूर्वपक्षे उच्यते अत्र तावत् हिरण्यगर्भस्य एव प्रतिपादनं सम्भवति कार्यब्रह्मणः एव प्रतिपादनं सम्भवति इति। किमर्थम् इति चेत् अत्र ब्रह्मलोकप्राप्तिः फलत्वेन उच्यते इति। अत्र देशपरिच्छिन्नत्वरूपफलं तावत् परब्रह्मणः न सम्भवति ब्रह्मविद् ब्रह्मैव भवति इति अत्र परब्रह्मविषये उक्तत्वात् तत्र परब्रह्म उपासनाया परब्रह्मज्ञानस्य तावत् अत्र वस्तुतः अत्र मोक्ष एव फलम् इति कृत्वा अत्र ब्रह्मलोकप्राप्तिः इति उच्यते तत् तावत् हिरण्यगर्भ उपासनायाः एव फलं वक्तुं शक्यते इति अत्र तत्र प्रतिपादितं। ब्रह्मलोकप्राप्तिः ब्रह्मलोकप्राप्तिः हिरण्यब्रह्मलोकप्राप्तिः इति तत्र श्रुतिवाक्ये तावत् ब्रह्मलोकम् अस्ति तस्मात् तत्र ब्रह्मलोकप्राप्तिः इति तत्र उच्यते। ब्रह्मलोकः एकैव अत्र बहूनि ब्रह्मलोकानि सन्ति वा इति प्रश्नः वा? एकैव अस्ति इति मन्ये। अवान्तरविभागः वक्तुं शक्यते परन्तु लोकस्तु एक एव इति। ब्रह्मैव लोकः ब्रह्मलोकः इति तत्र कुमार तत्र पुनः अत्र संशयः भवति ननु परब्रह्मण उपासनविषये अपि तत्र छान्दोग्योपनिषदि चक्षुश्श्रुतो भवति इत्यादिरीत्या क्षुद्रफलत्वं
परब्रह्मदृष्ट्या ओङ्कारोपासना चक्षुश्श्रुतो भवति इति अत्र चान्दोग्ये श्रूयते तस्मात् परब्रह्म उपासनायाः अपि तत्र क्षुद्रफलत्वं श्रूयते इति अपि च अत्र कार्यं बाधैः अस्य गत्युपपत्तेः इति सूत्रमस्ति तत्र तावत् परब्रह्म उपासनायाः फलं तावत् ब्रह्मलोकप्राप्तिः इत्यादिरीत्या तत्र प्रतिपादितम् अस्ति तस्मात् अत्र किमर्थम् अत्र परब्रह्म उपासना नोच्यते इति तत्र प्रश्ने तावत् अत्र तावत् सगुणब्रह्मविद्या अहङ्कार उपासना तावत् तत्र उच्यते कार्यं बादरिः इति सूत्रस्य भाष्य अवसरे तावत् अत्र तावत् निर्गुणं ब्रह्म उच्यते निर्गुणब्रह्मस्य तावत् अत्र देशपरिच्छिन्नरूपफलं न सम्भवति इति समाधानम् उच्यते चेत् निर्गुणब्रह्मणः उपासना एव न सम्भवति अत्र तदेव ब्रह्म त्वं विद्धि नेदं यदिदम् उपास्यते इति अत्र निर्गुणब्रह्मणस्य गुणानि न सन्ति इति कृत्वा तत्र उपासना एव न सम्भवति इति तत्र उच्यते अपि च तस्मात् अत्र वस्तुतः पूर्वपक्षे दृश्यते चेत् अत्र परं च अपरं च इति एकतरम् अन्वेति इति उक्तत्वात् अत्र वस्तुतः अपरब्रह्म प्रणवोपासनं तावत् अपरब्रह्मदृष्ट्या क्रियते चेत् ब्रह्मलोकरूपफलं भवति परब्रह्मदृष्ट्या भवति चेत् उपासना क्रियते चेत् परब्रह्मरूपफलं भवति इति तत्र अत्र अस्मिन् वाक्ये तावत् ब्रह्मलोकप्राप्तिः इति फलं श्रूयते इति कृत्वा अत्र अपरब्रह्म उपासना एव सम्भवति इति अत्र प्रतिपादितम् अत्र पुनः प्रश्नः अत्र तावत् साक्षात् परशब्दः श्रूयते त्रिमात्रेण ओमित्येतेन वैक्षरेण परं ब्रह्म उपासीत इति किमर्थम् अपरं ब्रह्म इति स्वीक्रियते इति चेत् परत्वं तावत् हिरण्यगर्भे अपि वक्तुं शक्यते परत्वं तावत् हिरण्यगर्भस्य तावत् विराट अपेक्षया वक्तुं शक्यते तस्मात् अत्रापि सम्भवति पूर्वपक्षे अपि इति अपि च परत्वं भवतु नाम अत्र पुनः उच्यते अत्र सर्वत्र तावत् ईक्षणम् इति उच्यते चेत् ईक्षणं नाम दर्शनं तावत् सर्वदा तात्विकविषये एव सम्भवति अतात्विकविषये न सम्भवति अत्र वस्तुतः अत्र हिरण्यगर्भस्य तावत् परब्रह्मणः विषये दृश्यते चेत् परब्रह्मणः एव तात्विकविषयत्वं हिरण्यगर्भणस्य तावत् न तात्विकविषयत्वं सम्भवति इति कृत्वा अत्र परब्रह्म एव ईक्षति कर्मत्वेन स्वीकर्तव्यं किल इति प्रश्ने तावत् तत्र पूर्वपक्षे तत्र तावत् उच्यते पूर्वपक्षे वस्तुतः स्वप्ने अपि तत्र अपि च पुनः उच्यते अत्र तात्विकविषयत्वे एव ईक्षणं वक्तव्यम् अपि च परं पुरुषम् अभिध्यायित परं पुरुषम् ईक्षते इति ध्यान ईक्षणयोः एकविषयत्वम् उक्तं तस्मात् यदि मनसा कल्पितस्य ध्यानं सम्भवति नाम परन्तु ईक्षणं तावत् तात्विकविषयमेव तस्मात् यस्य ईक्षणं तावत् तस्य एव ध्यानविषयं सः एव ध्यानविषयः भवति इति कृत्वा अत्र उभयत्र अत्र परब्रह्म एव स्वीकर्तव्यम् इति उच्यते चेत् अत्र पूर्वपक्षे समाधानम् अत्र द्वेधा उच्यते अत्र यद् उक्तं समानविषयत्वम् इति तदेव न अङ्गीक्रियते इति किमर्थम् इति चेत् अत्र ध्यानः तावत् परपुरुषविषयः अत्र यः पुनयतं त्रिमात्रेण ओमित्येतेन अक्षरेण परं पुरुषम् अभिध्यायीत इति अत्र ध्यानः परपुरुषविषयः परन्तु ईक्षणं तु परात्परः इति उच्यते न तावत् परपुरुषविषयः इति एतस्मात् जीवगणात् परात् परं पुरुषम् ईक्षते इति तस्मात् परपुरुषः अन्यः परात् परपुरुषः अन्यः इति कृत्वा ध्यान ईक्षणयोः समानविषयत्वमेव न सम्भवति इति एकः समाधानः अपि च अत्र यद्यपि एकविषयत्वं उच्यते चेदपि सर्वदा ईक्षणं तावत् तात्विकविषये एव इति न वक्तुं शक्यते स्वप्ने तावत् अतात्विकविषयाणि बहूनि दृश्यन्ते तत्रापि दर्शनम् अस्ति दर्शनम् इति चेत् ईक्षणं तस्मात् ईक्षति कर्मत्वेन अतात्विकविषयाणि अपि सम्भवति इति तत्र समाधानम्
तत्र स्वप्ने तावत् भवतु नाम, परन्तु लोके विद्यमानानां विषयाणां तावत् वस्तुतः तात्विकत्वमेव औत्सर्गिकम् इति उच्यते। तस्मात् यद् औत्सर्गिकं तदेव स्वीक्रियता नाम किमर्थम् औत्सर्गिकविषये बाधः अङ्गीक्रियते इति यदि सिद्धान्ते उच्यते चेत् तत्र उच्यते पूर्वपक्ष यत् प्रायिकं तदेव औत्सर्गिकं। तत्र हिरण्यगर्भविषये तावत् अतात्विकम् इति उच्यतां सिद्धान्तपक्षे केवलं परब्रह्मविषये तत्र उपासना एव तात्विकम् इति उच्यते चेत् तत्तावत् न औत्सर्गिकं परन्तु विरलमेव। तत्र लोके बहूनि विषयानि दृश्यन्ते, तत्सर्वम् अतात्विकम् इति अङ्गीकृत्य तस्मात् तदेव औत्सर्गिकं। नाम यद् औत्सर्गिकम् अतात्विकविषये ईक्षणं दर्शनमेव औत्सर्गिकम् इति लोके दृश्यते। तस्मात् अत्रापि अतात्विकविषयः हिरण्यगर्भः तत् दृश्यतां नाम, तस्मात् अत्र हिरण्यगर्भः एव वक्तुं शक्यते इति। अपि च यदि अत्र हिरण्यगर्भः अतात्विकः इति उच्यते चेत् इतः पूर्वमेव उक्तं तत्र निर्गुणब्रह्मणः तावत् उपासना न सम्भवति इति। तस्मात् अत्र ध्यानः तावत् अतात्विकः, ईक्षणं तावत् तात्विकः इति तत्रापि भेदः अवश्यं भवति इति उभयोः तत्र उभयोः एकविषयत्वं न सम्भवति इति। अपि च अत्र पूर्वपक्षे अत्र कथमं वा तेन लोकं जयति इति प्रश्नानुसारेण ब्रह्मलोकप्राप्तिः इति फलम् उच्यमानत्वात् अवश्यम् अत्र हिरण्यगर्भ उपासना एव स्वीकर्तव्या इति अत्र पूर्वपक्षे प्रतिपादितम्। एवं प्राप्ते भगवान् सूत्रकारः वदति ईक्षति कर्मव्यपदेशात् सः इति। अत्र प्रथमतः अत्र ईक्षणध्यानयोः कार्यकारणयोः एकविषयत्वमेव अत्र अङ्गीक्रियते। अत्र एकविषयत्वं नियम्यते इति कृत्वा अत्र ध्यानविषये तावत् मनसा परिकल्प्यमानस्य तावत् ध्यानः सम्भवति नाम, परन्तु ईक्षणस्य तावत् केवलं तात्विकविषयमेव अत्र अङ्गीक्रियते। तस्मात् सः परमेश्वरः एव ईक्षति कर्मत्वेन प्रतिपाद्यते इति अत्र सूत्रार्थः। अत्र पूर्वपक्षे उक्तं किल अत्र स्वप्ने अपि भवति इति। सः परमेश्वरः एव ईक्षति कर्मत्वेन प्रतिपाद्यते। सः एव ध्येयः, स एव ध्येयः पुरुषः अपि स एव इति तत्र तत्र ईक्षणविषये तत्र संशयः नास्ति। ध्येयः कः इत्येव संशयः। तत्र ईक्षति कर्मव्यपदेशात् सः इति सूत्रार्थः। तत्र ईक्षति कर्मव्यपदेशात् परमेश्वरः इति चेत् परमेश्वरः कः? यः ध्येयः पुरुषः स एव परमेश्वरः निर्णीय उभयोः एकविषयत्वम् अङ्गीकृत्य यः ईक्षति कर्मत्वेन प्रतिपाद्यते सः एव ध्येयविषयः। तस्मात् अत्र परमेश्वरः एव अत्र प्रतिपाद्यते उपास्यत्वेन इति अत्र सूत्रार्थः। ननु इतः पूर्वम् उक्तं किल स्वप्नादौ तावत् तत्र अतात्विकविषयस्यापि तत्र ईक्षणं सम्भवति इति चेत् तत्र उच्यते यत्र बाधः भवति तत्र भवतु नाम, परन्तु यत्र बाधः नास्ति तत्रापि अतात्विकविषयमेव स्वीकर्तव्यम् इति नियमः न अङ्गीक्रियते। तात्विकविषये एव वक्तव्यम् इति सत्यविषयस्यैव अत्र ईक्षणम् अङ्गीक्रियते। अपि च अत्र हिरण्यगर्भ उपासना इति स्वीक्रियते चेत् अत्र ब्रह्मलोकप्राप्तिः इति उच्यते। तत्र ब्रह्मलोकप्राप्ति अनन्तरं पुनः तस्य हिरण्यगर्भस्य दर्शनम् अर्थसिद्धः एव। पुनः तत्र अर्थसिद्धत्वात् अत्र ईक्षति कर्मत्वेन हिरण्यगर्भः वक्तव्यम् इति आवश्यकता नास्ति इति कृत्वा तत्र तावत् हिरण्यगर्भस्य एव व्यपदेशत्वं न सम्भवत्येव इति। तत्र पुनः संशयः भवति यदि ब्रह्मलोकप्राप्तिः इति चेत् तदनन्तरं तावत् क्रममुक्त्या तावत् पुनः परब्रह्मदर्शनमपि अर्थसिद्धः एव किल। तत्रापि एतादृशदोषः भवति इति चेत् तत्र उच्यते
तत्रापि महाभिषक् प्रवृत्तीनां ब्रह्मलोक अनन्तरमपि पुनः पुनरावृत्तिः दृश्यते, तत्र व्यभिचारः अस्ति इति कृत्वा सर्वत्र अत्र महाभारते अत्र शन्तनु इति आसीत् किल, शन्तनोः इतः पूर्वजन्मे तावत् महाभिषः इति आसीत्। महाभिषः तत्र गङ्गा सह महाभिषहो महाभिषक् इति वा इति महाभारते अस्ति इति। तस्याः गङ्गायाः सह तत्र दृश्यमानेन तस्य तावत् ब्रह्मलोके सत्त्वे अपि तत्र गङ्गायाः सह तत्र जन्म भवितव्यम् इति तत्र आदेशः आसीत् इति कृत्वा पुनः जन्म अभवत् महाभिषक्। तस्मात् सर्वत्र तावत् ब्रह्मलोकप्राप्ति अनन्तरं पुनः जन्म न भवति इति आवश्यकता नास्ति इति इत्येव तत्र प्रतिपाद्यते। पुनरावर्तनं तत्र यासाम् उपासनानां तावत् तत्र ब्रह्मलोकप्राप्तिः तदनन्तरं क्रममुक्तिः इति अत्र प्रमाणमस्ति। तासाम् उपासनानामेव अत्र क्रममुक्तिः इति अङ्गीक्रियते। सर्वदा तस्मात् सर्वदा ब्रह्मलोकप्राप्त्यनन्तरं जन्म नास्ति इति न अङ्गीक्रियते इति। तस्मात् अत्र हिरण्यगर्भः तावत् तस्य उपासना न वक्तव्या अर्थसिद्धत्वात् इति। अत्र तावत् अर्थसिद्धत्वं नास्ति इति तत्र अङ्गीक्रियते। तत्र छान्दोग्ये इमं मानवम् आवर्तं नावर्तन्ते इति अपि श्रुतिवाक्यमस्ति इति। तदनन्तरं तस्मात् अत्र हिरण्यगर्भ उपासनाय वक्तव्यम् इति, हिरण्यगर्भ उपासना वक्तव्यम् इति उच्यते। अपि च अत्र एकवाक्यत्वम् अङ्गीकर्तव्यं तत्र। सः त्रिमात्रेण यः ओम् इत्येतेन अक्षरेण परब्रह्म अभिध्यायेत इति यः ओंकार उपासना क्रियते सः पाप्मना विनिर्मुक्तः भवति। सः एव अत्र ब्रह्मलोक सः एव तत्र उच्यते। तत्र यथा पादोदरः तथा एवं वै स पापणा सामभिरुन्नीयते ब्रह्मलोकं। स एव तेजसी सूर्यसम्पन्नः, स एव पापभिर्विनिर्मुक्तः भवति, सः एव तत्र सामभिरुन्नीयते ब्रह्मलोकम् इति, सः एव तस्यैव ब्रह्मलोकप्राप्तिः भवति इति कृत्वा स सामभिरुन्नीयते ब्रह्म, सः सामभिरुन्नीयते ब्रह्मलोकम्। सः यः उपासकः सः सामभिरुन्नीयते ब्रह्मलोकम्। अर्थं स्वीक्रियते तद् पृथक् पदमेव। परं कर्तृनिर्देशः आवश्यकः। वेदवाक्ये विभज्य वक्तुं शक्यते वा इति। परन्तु भगवत्पादानां व्याख्यानं सः सामभिः उन्नीयते ब्रह्मलोकम् इत्येव श्रुतिवाक्यमस्ति, तत्र विभज्य वक्तुं शक्यते वा इति। तस्मात् अत्र एकवाक्यं वक्तव्यम् इति कृत्वा तत्र अवश्यं तत्र परपुरुषः ध्येयविषयः पुरुषः ईक्षणविषयः इति तत्र न वक्तव्यम् इति अत्र। अपि च अत्र उच्यते ननु अत्र हिरण्यगर्भ ब्रह्मलोकप्राप्तिः इति हिरण्यगर्भ उपासनायाः लिङ्गमस्ति किल, किमर्थं तत् त्यक्त्वा परब्रह्म उपासना इति स्वीक्रियते चेत् अत्र उभयलिङ्गमपि अस्ति, परब्रह्म उपासनायाः लिङ्गमपि अस्ति, अपरब्रह्म उपासनायाः लिङ्गमपि अस्ति इति कृत्वा, परन्तु प्रकरणम् इदम् अत्र परब्रह्म उपासनायाः एव प्रकरणम् इति कृत्वा अत्र तावत् एकवाक्यत्वम् अङ्गीकर्तव्यम् इति। परन्तु अत्र एकवाक्यत्वं सर्वदा अङ्गीकर्तव्यम् इति न, अत्र एकमात्र उपासना द्विमात्र उपासना इत्यादिरीत्या श्रूयते तत्र तस्मात् तत्र अवश्यं वाक्यभेदः अङ्गीकर्तव्यं किल कथम् एकवाक्यत्वम् उच्यते इति चेत् तत्र समाधानम् उच्यते वैश्वानर अधिकारणन्यायेन इति। अत्र वैश्वानर अधिकरणे तावत् यथा अष्टकपालो भवति, नवकपालो भवति, एकादशकपालो भवति इति सर्वम् उक्त्वा तदनन्तरं तावत् अत्र 12 कपालो भवति इति उक्तं।
तत्र 12 कपाल तत्र अन्ते गत्वा 12 कपालद्रव्यक तत्र वैश्वानरदेवताक यागः अत्र विधीयते इतः पूर्वं यद् अष्टाकपालं नवकपालं यत् सर्वम् उक्तं ते सर्वे अपि अर्थवादाः स्तुतयः इति 12 कपालरूपवाक्यस्य स्तुतिरूपेण अङ्गीक्रियते एवं अत्रापि अत्र एकमात्रेण उपासना द्विमात्रेण उपासना इति वस्तुतः लोके नास्ति परन्तु ओंकारस्य अयं महिमा येन एकमात्रेण उपासना क्रियते चेदपि तत्र मनुष्यलोकप्राप्तिः द्विमात्रेण उपासना क्रियते चेदपि अत्र अन्तरिक्षलोकप्राप्तिः इति तत्र अवयवस्य स्तुतिः क्रियते चेत् अवयवी अपि स्तुतो भवति इति अत्र नियमः वैश्वानराधिकरणनियमः एवम् अत्र वस्तुतः वाक्यभेदः नास्ति इति कृत्वा अत्र परमेश्वरस्य परब्रह्मणः एव उपासना अत्र अङ्गीक्रियते इति अत्र उच्यते तस्मात् यदुक्तं ब्रह्मलोकरूप परिच्छिन्नफलम् उक्तम् इति तदपि न वक्तुं शक्यते तत्र वस्तुतः क्रममुक्तिः अङ्गीक्रियते सिद्धान्ते अत्र ब्रह्मलोकप्राप्तिः तदनन्तरं परब्रह्मदर्शनम् अत्र मोक्षः इति तस्मात् अत्र परब्रह्म उपासना एव अत्र उच्यते इति इतः पूर्वाधिकरणे अक्षराधिकरणे अक्षरम् अम्बरान्तदुतेः इत्यत्र अक्षरशब्दस्य तत्र रूढ्यर्थः तत्र स्वरादौ यद्यपि रूढ्यर्थः परन्तु तत्र पृथ्वीधारणादि तत्र अम्बरान्तधारणादि लिङ्गसत्त्वात् तत्र अक्षरशब्दः परं ब्रह्म इति उक्तम् एवम् अत्रापि अत्र ब्रह्मलोकरूपफलश्रवणात् अत्र यद्यपि परशब्दः परब्रह्मणि एव वक्तुं शक्यते परन्तु अत्र हिरण्यगर्भे अपि वक्तुं शक्यते इति पूर्वाधिकरणेन अस्य अधिकरणस्य दृष्टान्तसङ्गतिः इति पूर्वाधिकरणे तावत् हिरण्यगर्भ उपासना तस्य फलं तावत् ब्रह्मलोकप्राप्तिः सिद्धान्ते तावत् ब्रह्मलोकप्राप्तिः तदनन्तरं क्रममुक्तिः इति परब्रह्म उपासना परब्रह्म मोक्षप्राप्तिः इति कृत्वा यथाशक्ति समापयामि वाक्यानि वक्तुं इच्छामि एवं विधः पन्थाः अन्यत्र कुत्रापि न दृश्यते तत्र यदा महान्तः बहुशास्त्रनिष्णाताः गौडा वेङ्कटेश्वरशास्त्री महाभागाः आसन् बहुशास्त्रनिष्णाताः इति सार्थकपदप्रयोगः मया उक्तः तत्र आङ्ग्लविद्यायां यादृशं वैशिष्ट्यं तादृशं वैशिष्ट्यम् अन्यासु भाषास्वपि तेषां महानुभावानामस्ति
शास्त्रेष्वपि यत्किमपि शास्त्रं स्वीक्रियतां तत्र भाषन्ते स्म। ते यदा अवर्तन्त तथैव इदानीं तेषां पुत्राभ्यां शिष्यैः इयं सभा प्रचाल्यते। इदानीं गोडा वेङ्कटेश्वरशास्त्रिणः न सन्ति इति नैव अनुभवः अनुभूयते, नैव अनुभूयते। एवं ते एव सन्ति इति अत्र कुत्रचित् ते एव सन्ति इति भावना जायते, तथा इयं सभा निरुह्यते। प्रायशः भारतदेशे एवंविधा सभा अन्यत्र कुत्रापि मया तु न दृष्टा। शिष्यैः तेषां पुत्राभ्यां च इयं सभा निरुह्यते अत्यन्तं श्रद्धया। अयमेकः विशेषः, अत्यन्तं श्रद्धया। किञ्चित् कश्चन सन्दर्भः आगतः अस्माकं गुरूणां समीपे, ब्रह्मीभूतानां गोडा सुब्रह्मण्यशास्त्रिणां सकाशे कस्मिंश्चित् सन्दर्भे मया पृष्टं, ज्ञानं प्रधानं वा अथवा श्रद्धायाः प्राधान्यं वा इति कस्मिंश्चित् सन्दर्भे, कः सन्दर्भः इति अहं न स्मरामि। अयं तु प्रश्नः मया पृष्टः। तदानीं तैरुक्तं एवं श्रद्धाया एव प्राधान्यं। श्रद्धा, यदि श्रद्धा भवति तर्हि ज्ञानं वर्धते। प्रथमतः श्रद्धायाः आवश्यकता अस्ति इति तैः साक्षात् एतानि पदान्येव तैः उक्तानि। तादृशी श्रद्धा अत्र शिष्येषु, गोडा वेङ्कटेश्वरशास्त्रिणां शिष्येषु पुत्रयोश्च दृश्यते। भोः, ज्ञानं सर्वेषामपि किञ्चित् अधिकं भवति, किञ्चित् न्यूनं भवति। ज्ञानं तु परिच्छिन्नमेव किल, अपरिच्छिन्नं ज्ञानं तु परमेश्वरस्य एव। परन्तु अत्र श्रद्धा वर्तते इति अभिनन्दनीयः अयं विषयः। इदानीम् ईश्वरमहाशयेन इदानीं वाक्यार्थः कृतः। मयापि बहुवारम् ईषति कर्मव्यपदेशाधिकरणे वाक्यार्थः कृतः। एते विषयास्तु मया न दृष्टाः। अदृष्ट्वा तत्र अन्ये विषयाः, तत्र भाष्ये ये विषयाः ते उक्ताः, एतैस्तु श्रद्धा अत्यन्तम् अभिनन्दनीया। प्रथमतया मया उक्तं, ज्ञानविषये तु अनन्तरमेव आगच्छति। इदानीं श्रद्धा अभिनन्दनीया। ज्ञानं तु कुत्रचित् अधिकं वर्तते, कुत्रचित् न्यूनं वर्तते, वर्धते किल। श्रद्धा वर्तते चेत् ज्ञानं वर्धते। अतः एतादृशी सभा अवश्यम् आगन्तव्यमिति मनसि भावना जायते। गोडा वेङ्कटेश्वरशास्त्रिणां सभा, स्मारकसभा, तैः गुरूणां विषये तेषां महती भक्तिः आसीत्। इदानीं स्मारकतया तैः क्रियते स्म। इदानीं गोडा वेङ्कटेश्वरशास्त्रिणामपि स्मारकत्वेन इयं सभा, तेषां गुरूणाम् एतेषां स्मारकत्वेन इयं सभा निरूह्यते इति अस्माकं महती प्रीतिः जायते अत्र आगमने। इयं विशिष्टसभा इत्यस्य कथने कारणम् अन्यदपि वर्तते। महान्तः पण्डिताः आगताः अत्र सभायाम्। अन्यत्र सभायाम् एवं रीतिः नास्ति। स्वामिनाथशास्त्रिणः आगताः महान्तः अस्मिन् वयसि, एवं कृष्णमूर्तिशास्त्रिणः आगताः। तेषाम् उपस्थितिरेव सभायाः औन्नत्यस्य कारणं भवति। एवं मणिद्राविडशास्त्रिणः, एवं देवनाथाचार्याः, महान्तः पण्डिताः आगताः। अत्र शोभा बहु अस्ति, अस्याः सभायाः शोभा अस्ति। एवं सत्यपि मम अत्र स्थानं कल्पितं चेत्, एवं सत्यपि केवलं तेषां कुटुम्बपरिचयः, गोडा वेङ्कटेश्वरशास्त्रिणां कुटुम्बेन साकं, पुत्राभ्यां साकम्, एवं शिष्यैः साकं परिचयः बहु
अधिकः अस्ति इति कारणेन ते मां प्रति उक्तवन्तः। अतः मया अत्र स्थितं वस्तुतः सर्वाध्यक्षाः स्वामिनाथशास्त्रिणः एव महान्तः पण्डिताः सन्ति, एवम् अन्ये पण्डिताः विराजन्ते। केवलं निर्वहणार्थं किञ्चित् नाम पठनीयम्, एतादृशं निर्वहणं कर्तव्यम् इति मत्या ते मां प्रति उक्तवन्तः। अतः मया अत्र स्थितम् इति विज्ञापना क्रियते। एवमुक्त्वा इयं सभा किञ्चित् कालानन्तरं पुनः अनुवर्तते इत्युक्त्वा अत्र सर्वेभ्यः कृते प्रणामाः मया वितीर्यन्ते, उच्यन्ते। प्रणामः। इदानीम् अल्पाहारसमयः। மேலே உட்காந்துக்கலாம் இல்லையா? அங்கே சேர் போட்டு ஸ்டூலில் உட்காந்துக்கலாம். Bırak.